ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणस्य अवान्तरप्रकरणे अपत्याधिकारप्रकरणे भवामः। अस्माकं क्रमे अस्य प्रकरणस्य 28 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः गृष्ट्यादिभ्यश्च इति सूत्रस्थः विचारः समाप्तिं प्रति नीतः। तत्सम्बद्धं सूत्रं च नाम गृष्ट्यादिभ्यश्च इति सूत्रसम्बद्धं सूत्रं तत्र दाण्डिनायन हास्तिनायनाधर्मणिकजैह्मा शिनेयवाशिनायनिभ्रौणहत्यधैवत्यसारवैक्ष्वाक मैत्रेय हिरण्मयानि इति तत्सम्बद्धं सूत्रमपि अस्माभिः तत्र पठितं। तस्मिन् सूत्रे ये शब्दाः निपातिताः तेषां निपातनव्यवस्था अपि अस्माभिः तत्र सूक्ष्मतया ज्ञाता। तत्र विशिष्य भ्रौणहत्य इति शब्दे तकारस्य निपातनं विहितं। तत्तकारनिपातनं तत्र धातोः कार्यम् उच्यमानं तत्प्रत्यये भवति इत्यस्याः परिभाषायाः ज्ञापकं भवति। सा च परिभाषा अस्माभिः ज्ञापिता। तस्याः परिभाषायाः अस्माभिः स्वरूपं दृष्टं, प्रयोजनं दृष्टं, तस्याः अर्थः च अवगतः। ततः मैत्रेयः, मित्रयोः अपत्यं मैत्रेयः इति तत्र उदाहरणम् अस्माभिः साधितं। स्त्रीलिङ्गे मैत्रेयी इत्यपि उदाहरणम् अस्माभिः साधितं। तदनन्तरम् अस्माभिः यस्कादिभ्यो गोत्रे इति सूत्रं तत्र पठितं। यस्कादिगणे ये शब्दाः पठिताः तेषां शब्दानाम् अस्माभिः आवर्तनं कृतं। द्वितीयाध्यायस्थमिदं सूत्रं। तत्र च अपत्यप्रत्ययस्य लुक् स्यात् बहुत्वे न तु स्त्रियाम् इति एवं तत्र बहुवचने मित्रयवः, मित्रयु इत्यस्य शब्दस्य बहुवचने मित्रयवः इत्येव रूपं भवति इति तत्र एकवचन द्विवचन बहुवचन रूपाणां च व्यत्यासः अस्माभिः तत्र सूक्ष्मतया ज्ञातः। एवञ्च यस्कादिगणपठितानां शब्दानाम् अस्माभिः पठितेषु शब्देषु मित्रयु शब्दमादाय विशिष्य तत्र विचारः कृतः। तत्र प्रथमशब्दः यः यस्क इति शब्दः पठितः तस्यापि अस्माभिः तत्र रूपसिद्धिः अत्र दृष्टा। तत्र सूत्रे च तेनैवास्त्रियाम् इत्यस्मात् तद्राजस्य बहुषु तेनैवास्त्रियाम् इत्यस्मात् अस्त्रियाम् इति यत्पदम् अनुवर्तते तस्य पदस्यापि अत्र चारितार्थ्यं दृष्टं। तेन बहुवचने यास्क्यः इत्येव प्रयोगः भवति, यस्काः इति स्त्रीलिङ्गे न भवति इति अस्माभिः तत्र विशेषः कश्चन दृष्टः इति एतावान् विषयः अस्माभिः गतपाठे पठितः। एवञ्च 28 पाठाः तद्धितप्रकरणस्य समाप्तिं गताः। इदानीं तावत् 29 पाठः तद्धितप्रकरणस्य भवति तत्र आरब्धः। अस्मिन् प्रकरणे वयं तत्र अग्रिमं सूत्रं पठिष्यामः। तद् अग्रिमं सूत्रं तावत् तदेव द्वैतीयकम् एव भवति, अर्थात् द्वितीयाध्यायस्थम् एव भवति। यस्कादिभ्यो गोत्रे इति यत्र वयं क्रमे स्मः ततः अग्रे एव इदमपि अस्माभिः इदानीं पठ्यमानं वर्तते।
तर्हि नवविंशे पाठे अस्मिन् तत्सूत्रम् इत्थमारभ्यते अस्माभिः। अत्रे भृगुकुत्सवसिष्ठगोतमाङ्गिरोऽभ्यश्च इति सूत्रस्य पदच्छेदं यदि पश्यामः, पदपरिचयं यदि कुर्मः, तर्हि अत्र सूत्रे द्वे पदे स्तः। केते? प्रथमं पदम् अत्रि भृगुकुत्सवसिष्ठगोतमाङ्गिरोऽभ्यः इति। द्वितीयं पदं च। कथं विग्रहः इति चेत् तत्र अत्रिश्च भृगुश्च कुत्सश्च वसिष्ठश्च गोतमश्च अङ्गिराश्च इति अङ्गिरस् शब्दः भवति। तस्य प्रथमाविभक्तेः एकवचने अङ्गिराः, अङ्गिरसौ, अङ्गिरसः एवं रीत्या रूपाणि भवन्ति। तर्हि अङ्गिराश्च अत्रिभृगुकुत्सवसिष्ठगोतमाङ्गिरसाः तेभ्यः अत्रिभृगुकुत्सवसिष्ठगोतमाङ्गिरोभ्यः एवं रीत्या, यथा मनसशब्दस्य मनोभ्यः इति खलु भवति पञ्चम्याम् अथवा चतुर्थ्यां, तद्वत् अत्रापि अङ्गिरोभ्यः इति नाम समस्तपदस्य एवं रीत्या अत्र विग्रहः ज्ञातव्यः। इतरेतरयोगद्वन्द्वः अत्र भवति। समीचीनं। ततः अत्र किं अनुवर्तते तद् अस्माभिः इदानीम् अत्र चिन्तनं करिष्यते। अत्र गतसूत्रात् गोत्रे अपि च तत्र नक्षत्रियार्षञितो योनिलुगणयोः इत्यस्मात् लुक् तद्राजस्य बहुषु तेनैव स्त्रियाम् इति च सूत्रं तद्राजस्य इति पदवर्जम्, अर्थात् तस्मात् सूत्रात् बहुषु तेनैव स्त्रियाम् इति अनुवर्तते इत्यर्थः। समीचीनम्। अस्तु, व्याख्यातारम् अनुसरामः। किं कथयति? पूर्वसूत्रात् गोत्र इति तत्र यदनुवृत्तं तच्च सर्वम् इहानुवर्तते। तदेव सर्वं मया पूर्वमुक्तमेव। नाम यस्कादिभ्यो गोत्रे इत्यस्मात् गोत्रे इति अनुवर्तते। यस्कादिभ्यो गोत्रे इत्यत्र च यद्यदनुवृत्तं तत्तत्सर्वम् अत्रापि अनुवर्तते इति। तर्हि तत्र किं किम् अनुवर्तते इति सर्वम् उक्तमेव मया पूर्वं। तदाह एभ्यो गोत्रेति नाम सूत्रार्थं कथयति। किं कथयति? एभ्यः गोत्रप्रत्ययस्य, एवं खलु, नाम एते ये अत्र्यादयः परिगणिताः अत्र सूत्रे अत्रि भृगु कुत्स वसिष्ठ गोतम अङ्गिरस् एते कति सन्ति? 6 सन्ति। तदेव कथयति अग्रे। अत्रेः भृगोः कुत्सस्य वसिष्ठस्य गोतमस्य अङ्गिरसश्च अपत्यानि पुमांसः इति विग्रहाः, नाम एवं रीत्या अत्र विग्रहाः भवन्ति इति। समीचीनम्। अग्रे कथयति तत्र अत्रेः इतश्चानयः इति ढकः अनेन लुकु इति। नाम तत्र अत्रि इति शब्दस्य इकारान्तत्वं भवति खलु, अतः तत्र तस्य इकारान्तत्वात् इतश्चानीयः इति यत् सूत्रम् अस्माभिः पूर्वं पठितं तेन अपत्यार्थकः ढक् इति प्रत्ययः प्राप्तः। एवं खलु? तस्य बहुत्वे, तत्कृते बहुत्वे वक्तव्ये तस्य लुक् भवति। अतः एकवचने आत्रेयः, द्विवचने आत्रेयौ, बहुवचने आत्रेयाः इति न, अपि तु अत्रयः। कुतः? बहुवचने अत्र तस्य लुक् भवति। समीचीनम्। अतः अत्रयः इत्येव बहुवचने प्रयोक्तव्यं, नाम बहुवचने अस्य इकारान्तता एव भवति इत्यर्थः। समीचीनम्।
अग्रे कथयति। इतरेभ्यस्तु ऋष्यण इति बोध्यं। समीचीनं। नाम इतरशब्दाः के भृगु कुत्स वसिष्ठ गौतम अंगिरस्, तेभ्यः ऋष्यण ऋष्यण अर्थात् तत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन तत्र अण् भवति, नाम सः अण् प्राप्तः बहुवचने अपि, परन्तु बहुवचने तु तस्य लोपः भवति अत्रिभृगु इत्यादि सूत्रेण। अतः तत्र तस्य लुकि सति कथयति अग्रे लुकि आदिवृद्धेर्निवृत्तिः, नाम लुकि सति आदिवृद्धिः न भवति। अतः तत्र भृगुशब्दात् अणि एकवचने भार्गवः, द्विवचने भार्गवौ, बहुवचने तु भार्गवाः इति न भवति, परन्तु भृगवः इत्येव भवति। भृगोः अपत्यानि भृगवः, गोत्रापत्यानि, गोत्रञ्च अत्र तदेव लौकिकमेव विवक्षितम् अस्ति इत्यपि मनसि स्मर्तव्यम्। अपत्यं पौत्रप्रभृतिगोत्रम् इति न। अस्तु, ततः कुत्सस्य अपत्यम् एकवचने कौत्सः, द्विवचने कौत्सौ, बहुवचने तु कुत्साः इत्येव, न तु कौत्साः। कुतः? अत्रिभृगु इत्यनेन बहुत्वे तद्बहुत्वे विवक्षिते लुक् भवति। उक्तं खलु मूले सूत्रार्थे एभ्यः गोत्रप्रत्ययस्य लुक् स्यात् तत्कृते बहुत्वे न तु स्त्रियाम् इति। समीचीनं। वसिष्ठाः एवं खलु अत्रापि ऋष्यणि सति एकवचने तु वासिष्ठः, द्विवचने च वासिष्ठौ, परन्तु बहुवचने वासिष्ठाः इति न भवति, अपि तु वसिष्ठाः इत्येव भवति इत्यर्थः। समीचीनम्। एवमेव गौतमस्य अपत्यं, गोत्रापत्यं अथवा अपत्यं, तत्र एकवचने तु गौतमः, द्विवचने गौतमौ, बहुवचने तु गौतमाः इत्येव भवति। तत्र अपत्यार्थकस्य प्रत्ययस्य लुक् भवति इति। समीचीनं। बहुवचने तावत् तत्र अङ्गिरसः इति प्रयोगः भवति, एवं खलु। तत्रापि ऋष्यण भवति, अङ्गिरस् अण्, तत्र एकवचने आङ्गिरसः, द्विवचने आङ्गिरसौ, बहुवचने तु अण् न भवति, अतः आङ्गिरसाः इति न भवति, परन्तु अङ्गिरस् इत्यस्मात् यः आगतः अपत्यार्थकः अण्, तस्य बहुत्वे तत्कृते बहुत्वे लुक् भवति, अतः बहुवचने अङ्गिरसः इत्येव तत्र उदाहरणं भवति इति अस्माभिः अत्र उदाहरणानां सिद्धिः ज्ञातव्या। एवञ्च अयं विशेषः कश्चन अस्ति। अतः ऋषिनामसु ऋषिनामभ्यः अपत्यार्थः यदि अस्माभिः विवक्षणीयः तर्हि अवश्यमेव तत्र इमानि ऋषिनामानि तत्र बुद्धौ स्थापनीयानि। तत्र बहुत्वे अपत्यार्थकः प्रत्ययः न तिष्ठति इति स्मर्तव्यम्। समीचीनम्। एतावान् विशेषः एतत् सूत्रगतः भवति अत्रिभृगु इत्यादि सूत्रे भवति। इदानीं वयं यथाक्रमम् अग्रिमं सूत्रम् अनुसरामः। अग्रिमं सूत्रम् एवं भवति। तत्र बह्वच इयः प्राच्य भरतेषु इत्युच्यते। सूत्रस्य पदच्छेदः द्रष्टव्यः। बह्वचः अष्टाध्याय्यामपि क्रमशः, नाम अष्टाध्यायीक्रमः एव अत्र लुकः विषये अपि आश्रियमाणः वर्तते ग्रन्थकारेण। बह्वचः इति पञ्चमी विभक्तेः एकवचनम् अस्ति। ततः इयः इति षष्ठी विभक्तेः एकवचनम् अस्ति। ततः प्राच्यभरतेषु इति सप्तमी विभक्तेः बहुवचनान्तता वर्तते। समीचीनम्। तत्र बह्वचः इत्यस्य विग्रहः उच्यते। द्रष्टव्यः विग्रहः कः, कथं? बहवः अचः यस्मिन् सः बह्वच् बहुव्रीहिः वर्तते।
तस्मात् बहुवचः एवं रीत्या प्राच्यभरतेषु इत्यस्यापि विग्रहः द्रष्टव्यः। प्राक्षुभवाः प्राच्याः, तत्र भवः इत्यस्मिन् अर्थे तत्र यत् इत्यादि प्रत्ययः भवति अग्रे आगमिष्यति अस्माकं, तत्र भवः इति एषा व्यवस्था अपि अग्रे ज्ञास्यते। एवं तर्हि प्राक्षुभवाः प्राच्याः, अग्रे कथयति प्राच्याश्च भरताश्च प्राच्यभरताः इति। तेषु प्राच्यभरतेषु, समीचीनम्। इतरेतरयोगद्वन्द्वः अत्र वर्तते, एवं खलु। अस्तु, अत्र यस्कादिभ्यो गोत्रे इत्यस्मात् गोत्रे इत्यनुवर्तते, लुक् बहुषु तेनैव स्त्रियाम् इति च अनुवर्तते इति व्याख्यातारम् अनुसरामः। प्राच्ये उदाहरति इति कथयति, परन्तु मूले सूत्रार्थः यः उक्तः सः द्रष्टव्यः। किं कथयति मूले? बह्वचः परः यः इञ् प्राच्यगोत्रे भरतगोत्रे च वर्तमानः तस्य लुक् स्यात् इति। नाम बहुवचकः कश्चन अत्र शब्दः अपेक्षितः। तस्मात् परतः प्राच्यगोत्रे भरतगोत्रे च विवक्षिते, समीचीनम्। यः वर्तमानः वर्तते शब्दः, एवं खलु, यः वर्तमानः प्रत्ययः तस्य प्रत्ययस्य लुक् भवति इति अर्थः। अर्थात् पुनः इतोपि सरलतया वक्तव्यं यदि बहुवचनशब्दात् प्राच्यगोत्रे भरतगोत्रे च यः इञ् प्रत्ययः विहितः तस्य गोत्रप्रत्ययकृतबहुवचने लुक् भवति इति, एवं खलु। परन्तु अत्र अस्त्रियाम् इति आश्रितं न दृश्यते। नाम तस्य यथा गतसूत्रे तु न तु स्त्रियाम् इत्युक्तं, परन्तु प्रकृते न तु स्त्रियाम् इति नाश्रितं दृश्यते। अस्तु, द्रक्ष्यामः। नाश्रितं चेत् तस्य व्युत्पत्तेः अवरोधस्यापि कश्चन विषयः अत्र वक्तव्यः। अस्तु, उच्येत कदाचित् द्रक्ष्यामः अग्रे व्याख्यायां। नापि उक्तं यदि तर्हि एकवारं काशिकां द्रक्ष्यामः। भवतु। कथयति प्राच्ये उदाहरति पन्नागारा इति। मूले उदाहरणं दत्तं खलु, पन्नागाराः इति। कश्चन तत्र प्राच्यदेशीयः अथवा प्राच्यवास्तव्यः, प्राच्यदिशि वास्तव्यः पन्नागार इत्याख्यः। तत्रुच्यते पन्नागारस्य अपत्यानि इति विग्रहः क्रियते। पन्नागार इति शब्दः अकारान्तः इति कृत्वा अत इञ इत्यनेन इञ प्रत्ययः भवति। तत्र एकवचने पान्नागारिः पूर्वं रूपं साधितमस्ति अस्माभिः, द्विवचने पान्नागारी, बहुवचने तु पान्नागारयः इति न भवति, परन्तु बहुवचने पन्नागाराः इत्येव भवति। कुतः? अपत्यार्थकस्य इञः लुक्त्वात्, अतः एव कथयति अतः इञ लुकु, नाम अतः इञ इत्यनेन तत्र लुक् भवति इत्यर्थः। एवं खलु। एवमेव तत्र भरतगोत्रे उदाहरति इति। किं युधिष्ठिरा इति मूले उक्तं खलु, युधिष्ठिराः। कथयति युधिष्ठिरस्य अपत्यानि इति विग्रहः। एतेषां भरतगोत्रं नाम भरतस्य सन्ततयः इमाः एते इति कृत्वा एतेषां वंशे पूर्वपुरुषः कश्चन भरताख्यः इति कृत्वा तस्य नाम इमे भरताः नाम भरतवंश्याः इति कृत्वा तत्र
भरतगोत्रे भरतस्य गोत्रीयाः इमे वर्तन्ते नाम पाण्डवानां युधिष्ठिरादीनां भरतः इति गोत्रं, यतः तेषां वंशस्य आरम्भः तस्मात् जातः इति तत्र तेषां गोत्रपरम्परा सा भरतगोत्रपरम्परा इति। अतः कथयति युधिष्ठिरस्य अपत्यानि इति विग्रहः। एवं खलु? तर्हि युधिष्ठिरस्य अपत्यं पुमान् इति इत्यत्र इयं प्रत्ययः भवति। एकवचने यौधिष्ठिरिः इति रूपं भवति, द्विवचने यौधिष्ठिरी इति भवति, बहुवचने तु यौधिष्ठिरयः इति न भवति, अपि तु युधिष्ठिराः इत्येव भवन्ति। एवं खलु? अतः तस्य एकम् उदाहरणमत्र दत्तम्। एवमेव अर्जुनोऽपि अस्ति। अतः एकवचने आर्जुनिः, द्विवचने आर्जुनी, बहुवचने तु अर्जुनः इत्येव भवति। तत्र वृत्तिग्रन्थे पूर्वं प्राच्यगोत्रेषु एकम् इतोपि उदाहरणं मन्थरैषणाः इति। तदर्थम् ऐतिह्यं द्रष्टव्यम्। अग्रे अत्र कश्चन विचारः उच्यमानः वर्तते। नाम व्याख्यातुः काचित् पङ्क्तिः अस्ति, तस्यां पङ्क्तौ किञ्चित् मम सन्देहः वर्तते। कदाचित् कालान्तरे गच्छता कालेन तस्य सन्देहस्य निवृत्तिः स्यात्, परन्तु सद्यः सन्देहः अस्ति। किं सः वदन्नस्ति तत् पश्यन्तु। कुरुलक्षणं ण्यं बाधित्वा बाह्वादित्वात् इयं तस्य लुक्, नाम युधिष्ठिरशब्दात् कुरुलक्षणः ण्य प्राप्तः भवति। तं ण्यं बाधित्वा बाह्वादित्वात् इञ इति प्रत्ययः तत्र भवति, तस्य च लुक् भवति इति कथयन्नस्ति। परन्तु कुरुलक्षणः ण्यप्रत्ययः केन विहितः इति मम जिज्ञासा। तत्र यदा मया चिन्तनं कृतं, सूत्रद्वयं पुरतः उपस्थितं ण्यप्रत्ययविधायकं। तत्र दित्यदित्यादित्यपत्युत्तरपदाण्यः इति। तत्र तु कुरुवंश्यस्य कापि चर्चा नास्ति। अपरञ्च तत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च तत्र कुरुवंश्यस्य चर्चा अस्ति, परन्तु तेन ण्या न विधीयते, तेन तु अण विधीयते। एकं सूत्रम् अन्यत् वर्तते, कुरुनादिभ्योऽण्यः इति। तत् सूत्रम् अस्माभिः अग्रे पठिष्यते। तत्सूत्रं तत्र किं कथयति चेत्, कुरुशब्दः यः वर्तते, अपि च नादयः ये शब्दाः वर्तन्ते, तत्र तस्य अर्थः उच्यते कुरुशब्दात्। नाम कुरु इति शब्दः तत्र विवक्षितः वर्तते, कुरुवंश्याः विवक्षिताः वर्तन्ते। कुरुशब्दात् नादिभ्यश्च प्रातिपदिकेभ्यः ण्यप्रत्ययः भवति। अणयोरपवादः इत्युच्यते। तर्हि तत्र कुरुशब्दात् उदाहरणं साध्यते कौरव्यः इति। तत्रापि च अर्थभेदः वर्तते। तत्र जनपदशब्दात् क्षत्रियात् इत्यस्मिन् अर्थे तत्र सः प्रत्ययः विधीयते, ण्यप्रत्ययः कौरव्यः इति साध्यते। अपत्यार्थे तु न। अपत्यार्थे तु अणेव, तत्र कौरवः इति उदाहरणं भवति। समीचीनम्। अतः तेनापि सूत्रेण अत्र युधिष्ठिरशब्दात् ण्यप्रत्ययः न वक्तुं शक्यते, यतः तत्र कुरुशब्दविशेषः विवक्षितः अस्ति, कुरुवंशविशेषः न विवक्षितः अस्ति इति मम मतिः सत्यः। तर्हि
कथम् अत्र कथयति कुरुलक्षणं ण्यं बाधित्वा इति। वस्तुतः अत्र वक्तव्यं कुरुलक्षणम् अणं बाधित्वा, यतः ऋष्यन्धकवृष्णिकुरुभ्यश्च बाह्वादित्वात् इञ् नाम तत्र बाह्वादिगणे युधिष्ठिरशब्दस्य युधिष्ठिरशब्दस्य बाह्वादिगणे पाठसामर्थ्यात् अणः बाधः भवति, अतः इञ प्राप्तः भवति। तस्य इञः तत्कृतबहुत्वे विवक्षिते लुक् भवति इति वक्तव्यं। समीचीनम्। अतः भवन्तः सुधीयश्रोतारः अत्र अस्याः पङ्क्तेः सङ्गत्यर्थं कञ्चन मार्गं पश्यन्ति तर्हि अवश्यं मां सूचयन्तु वैयक्तिकसम्पर्कं कृत्वा इति अहं प्रार्थये। परन्तु मम इतोपि सन्देहस्य दार्ढ्यं कुतः सञ्जातम् इति चेत् तत्र वयं तत्त्वबोधिनीं यदि पश्यामः, तत्त्वबोधिनी व्याख्यापि अतीव प्रामाणिकी व्याख्या इति मन्यते, दोषरहिता च व्याख्या इति मन्यते। बालमनोरमायां तु तत्र तत्र प्रमादाः दृश्यन्ते अपि, परन्तु तत्त्वबोधिन्यां तादृशाः प्रमादाः नापि दृश्यन्ते। अतः तत्र किं कथितवान् एषः, पश्यन्तु, तत्त्वबोधिन्यां पश्यन्तु, युधिष्ठिरा इति बहुष्वेव लुक् नयेह यौधिष्ठिरिः कुरुलक्षणं ण्यं एतां पङ्क्तिम् अस्यां पङ्क्तौ अवधानं कुर्वन्तु। कुरुलक्षणं ण्यं बाधित्वा बाह्वादित्वात् इञ नाम कुरुलक्षणः यः अयमपि ण्यम् एव प्रापयन्नस्ति आदौ, तं प्रबाध्य अत्र इञ भवति इत्युच्यते। अतः एषः ण्यः कथं वा सङ्गतः स्यात्, केन वा सूत्रेण प्राप्तः स्यात् इति जायते काचित् विचिकित्सा जिज्ञासा च। आम्, अणः प्राप्तिस्तु प्रायः भवितुम् अर्हति ऋष्यन्दकवृष्णिकुरुभ्यश्च इति कृत्वा, अतः अणं प्रबाध्य इञ अत्र बाह्वादित्वात् विधीयते इति यदि वदेम तर्हि सङ्गतिः स्याद्वा इति चिन्तयामि। ण्यप्रत्ययस्य प्राप्तौ तु सङ्गतिः नितान्तं चिन्तनीया इति मम कश्चन अत्र सन्देहः विप्रतिपत्तिर्वा अस्ति। भवतु। निश्चयेन भवन्तः श्रोतारः तत्र एतत् परिष्कर्तुं यतिष्यन्ते, समाधाने च लब्धे निश्चयेन भवान् मामपि बोधयन्ति इति अहं विभावयामि। अग्रे एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। इदानीं तत्र वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे परन्तु गतसूत्रे अस्माकं या शङ्का जाता अस्ति खलु, तां शङ्कां प्रति काशिकाकारः किं कथयति इति द्रष्टव्यम् एकवारं। सत्यं, सः तु न दृष्टः। किं सूत्रमस्ति? बह्वच इयः प्राच्य भरतेषु इति। बह्वच इयः प्राच्य भरतेषु। तत्र कथयति, बह्वच प्रातिपदिकात् यः इयः विहितः प्राच्यगोत्रे भरतगोत्रे च वर्तते तस्य बहुषु लुग् भवति। पर्णागाराः मन्थरैषणाः भरतेषु खल्वपि युधिष्ठिराः अर्जुनाः। बह्वच इति किं? तेन प्राप्तिविषये, प्रत्ययप्राप्तिविषये नोक्तम्। अत्र न्यासं पश्यामः चेत् भरताः, येषां भरताद्यः संज्ञाकारी ते भरताः पान्नागाराः इत्यादिषु उदाहरणेषु अत इय इति तस्य लुक् खलु। अस्तु, अङ्गीकुर्मः। न पन्नागाराः इत्यादिषु उदाहरणेषु इति कथयति, अत इय इति लुक्। परन्तु इय इति कं प्रबाध्य प्रवृत्तः इति तु न्यासे चर्चा न कृता। समीचीनम्। अतः तत्र
न्यासकारः तु दृष्टः, संस्कृतपदमञ्जरीकारोऽपि द्रष्टुं शक्यते, तेन काचित् चर्चा विहिता वा इति। किञ्च टीकाकाराः अन्यटीकाकाराः किं वदन्ति तदपि द्रष्टव्यं युधिष्ठिरविषये। युधिष्ठिराः हिन्दीटीकाकृतृषु एकः टीकाकारः सम्यक् लिखितवान् भोः, एषः गोपालदत्तजी अपि च गोविन्दाचार्यः। आभ्यां ऋष्यन्दकवृष्णिगुरुभ्यश्च इत्यनेन अण एव प्राप्तः दर्शितः वर्तते। सत्यम्, एकस्य वा समर्थनं लब्धम्। अतः अत्र अस्ति संशयावसरस्तु अस्ति, अतः कदाचित् असङ्गतिरेव एषा इति अस्माभिः चिन्तनीयं। भवतु नाम एका पदमञ्जरी अवशिष्टा द्रष्टुं, सापि द्रष्टुं शक्यते, भवन्तः अपि रिक्तकाले पश्यन्तु। परन्तु एकस्यां टीकायाम् अस्माकं विचाराय समर्थनं लब्धं। भवतु नाम अस्तु। इदानीं वयम् अग्रे गच्छामः। तत्र सूत्रम् अग्रिमं भवति, न गोपवनादिभ्यः इति। तस्य पदच्छेदः द्रष्टव्यः। तत्र न इति आद्यं पदं प्रथमाविभक्तेः एकवचनान्तं भवति। गोपवनादिभ्यः इति च अन्यत् पदं यद्वर्तते तत् पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः बहुवचनान्तं भवति। विग्रहः गोपवन आदिः येषां ते गोपवनादयः एवं रीत्या विगृह्यते। बहुव्रीहिसमासोऽत्र वर्तते। यस्कादिभ्यो गोत्रे इत्यतः लुक् गोत्रेति अनुवर्तते, लुक् बहुषु तेनैव अस्त्रियाम् इति च अनुवर्तते। बहुषु तेनैव इत्येतावदेव अत्र अनुवर्तनं स्वीकृतं वर्तते। अस्त्रियाम् इत्यस्य तु अनुवर्तनम् अत्र न दृश्यते, एवं खलु। आम्, तत्र प्रथमावृत्तिकारः कथयति यत् अस्त्रियाम् इत्यस्य अनुवृत्तिः पञ्चषष्टितमं सूत्रं प्रति गच्छति, सूत्रं यावदेव गच्छति। तर्हि पञ्चषष्टितमं सूत्रं किम्? अत्रिभ्रूकुत्सवशिष्टगौतमाङ्गिरोभ्यश्च इति एतावदेव अस्ति। इतः अग्रे अस्त्रियाम् इत्यस्य अनुवर्तनं न भवति। कुतः? व्याख्यानात्। अतः इदानीम् इतः अग्रे या व्यवस्था उच्यमाना वर्तते, नाम बह्वच इयः प्राच्य भरतेषु न गोपवनादिभ्यः इति, सा व्यवस्था स्त्रीलिङ्गे अपि प्रवर्तते इति बोधनीयम् इति अस्माभिः अवगन्तव्यम्। भवतु, व्याख्यातारमनुसरामः किं कथयति। विदाद्यन्तर्गणोऽयमिति तत्र मूले कथयति। मूले आदौ सूत्रार्थं कथयति। एभ्यः नाम केभ्यः? तत्र गोपवनादिगणे पठिताः ये शब्दाः तेभ्यः। परन्तु तत्र गोपवनादिगणे के शब्दाः पठिताः सन्ति इत्यस्ति खलु विचारः। पश्यन्तु, तर्हि ते शब्दाः एवं भवन्ति। गोपवन, शिग्रू, बिन्दु, भोगक, भाजन, शमिक, अश्ववतान, श्यामाक, श्यामक, श्यावली, श्यापर्ण, हरित, किन्दास, वह्यस्क, अर्कजूष, अर्कलूष, बध्योग, विष्णुवृद्ध, प्रतिबोध, रचित, रथीतर, रथंतर, गविष्ठ, निषाद, शबर, अलस, मठर, मृडाकु, सृपाकु, सृदु, पुनर्भू, पुत्र, दुहितृ, ननान्द्र, परस्त्री, परशुञ्च इति तत्र गणसूत्रमपि अस्ति। एवं च एते शब्दाः तत्र दृश्यन्ते। मित्राणि, एते शब्दाः अस्माभिः पूर्वं पठिताः वर्तन्ते। कथं पठिताः वर्तन्ते तदर्थं कथयति। पश्यन्तु, मूले पश्यन्तु ग्रन्थकारं।
बिदाद्यन्तर्गणोऽयं नाम तत्र अस्माभिः अनृष्यानन्तर्ये बिदादिभ्यो इति सूत्रं खलु पठितं। बिदादिगणे बहवः शब्दाः पठिताः। अतः तस्मिन् गणे एव अयं गोपवनादिगणः यः वर्तते सः अवान्तरगणः वर्तते, नाम तस्य गणस्य अन्तः वर्तते। यथा सर्वादिगणे एव त्यदादिगणः भवति खलु, तद्वत् अयमपि नाम गोपवनादिगणः बिदादिगणे अन्तर्भवति इति। अग्रे कथयति, ततश्च अयः ञयोश्च इति प्राप्तस्य लुङ् नेति भावः। बिदादिगणपठितेभ्यः शब्देभ्यः अयं प्रत्ययः विधीयते खलु, केन? अनृष्यानन्तर्ये बिदादिभ्यो इत्यनेन। अतः तस्य अयः ञञञोश्च इति सूत्रं पूर्वं पठितम् अस्माभिः, तेन प्राप्तः यः लुक् सः लुक् न भवति इत्युच्यते। वा न वा? निषेधः, इतः आरभ्य निषेधः उच्यमानः वर्तते। समीचीनं। तत्र उदाहरणानि द्रष्टव्यानि सन्ति अधुना। अग्रे किमपि उदाह्रियते, मूले पश्यन्तु। तत्र गौपवनाः शैग्रवाः एवं रीत्या उदाह्रियते। यद्यपि उदाहरणयोः चर्चा व्याख्यात्रा न कृता वर्तते, परन्तु अस्माभिः तु उदाहरणानि साधनीयानि एव। अतः तत्र गोपवनाः, गोपवनस्य गोत्रापत्यानि बहुवचने। तत्र गोपवनङस् इति अलौकिकविग्रहे सति अनृष्यानन्तर्ये बिदादिभ्यो इत्यनेन ऐ इति प्रत्ययः। एवं खलु, एकवचने तु अयम् ऐ प्रत्ययः तत्र तिष्ठति। एवं खलु, यतः अयं लुक् तत्र बहुषु इत्युच्यते। अपि च तत्र यञयोश्च इति यत् सूत्रं वर्तते, तेन सूत्रेण बहुवचने विद्यमानस्यैव लुक् क्रियते। यञः अञश्च गोत्रापत्यस्य बहुषु वर्तमानस्य स्त्रीलिङ्गस्य लुक् भवति इति तेन उच्यते। एवं खलु। अतः एकवचने तु अयम् अय तिष्ठति एव। तर्हि एकवचने तु गौपवनः इति रूपं भवति, द्विवचने गौपवनौ, बहुवचने गौपवनाः इति न भवति, अपि तु गोपवनाः इत्येव रूपं भवति इत्यर्थः। कश्चन गोपवनः, तस्य बहूनि अपत्यानि चेत् तानि बहूनि अपत्यानि गोपवनाः एवं रीत्या एव व्यवह्रियन्ते। अतः गौपवनः, गौपवनौ, बहुवचने तु तत्र नैव, बहुवचने अत्र लुक् प्राप्तः, अहं विपरीतं वदन्नस्मि। बहुवचने लुक् प्राप्तः, परन्तु सः न भवति, लुक् न भवति। कुतः? निषेधः खलु आरब्धः अस्माभिः, न गोपवनादिभ्यः। अतः बहुवचने अपि सः ऐ भवत्येव, आदिवृद्धिरपि भवत्येव। अतः तत्र बहुवचने अपि गौपवनाः इति रूपं भवति, नाम आदिवृद्धियुक्तं रूपं बहुवचने अपि भवति इति। अतः गौपवनः, गौपवनौ, गौपवनाः इत्येवं रीत्या रूपाणि तत्र भवन्ति। समीचीनं। ततः अस्माभिः उदाहरणान्तरं दत्तम् अस्ति वा, तद्द्रष्टव्यं। शैग्रवाः, शिग्रु इति अपि शब्दः तत्र वर्तते खलु, द्वितीयः एव शब्दः वर्तते। अतः बिदादिगणत्वात् अत्र ऐ यः प्राप्तः भवति, अनृष्यानन्तर्ये बिदादिभ्यो ऐ यः विधीयते, तस्य लुक् प्राप्तः भवति। केन? ञञोश्च इत्यनेन। परन्तु बहुवचने सः लुक् न भवति। अतः यथा एकवचने ऐ प्रत्ययस्य श्रवणं भवति, आदिवृद्धिश्च श्रूयते, शैग्रवः इति रूपं भवति, तद्वत् द्विवचने अपि शैग्रवौ तद्वत् आदिवृद्धेः श्रवणं
तत्र बहुवचने अपि भवत्येव। अतः बहुवचने तत्र शैग्रवाः। अतः कथं रूपाणि? शैग्रवः, शैग्रवौ, शैग्रवाः इत्येवं रीत्या अत्र रूपाणि अस्माभिः चिन्तनीयानि, निर्मेयानि। एवमेव अन्येपि शब्दाः ये गोपवनादिगणे पठिताः वर्तन्ते। यथा बिन्दुशब्दः पठितः वर्तते। बिन्दोः अपत्यं बैन्दवः, बैन्दवौ, बैन्दवाः एवं। अग्रे भौगकौ, भौगकः, भौगकौ, भौगकाः। अग्रे भाजनौ, भाजनः, भाजनौ, भाजनाः। एवं केचन शब्दाः मया अत्र पठ्यमानाः वर्तन्ते। मठरशब्दः अपि अस्ति एकः। अतः माठरः, माठरौ, माठराः नाम बहुत्वे अपि लुक् न भवति इति। पुत्रशब्दः अपि अस्ति, पश्यन्तु। तद्विषये पूर्वमपि चर्चा कृता अस्ति अस्माभिः। अतः पौत्रः, पौत्रौ, पौत्राः एवमेव। ननान्द्रशब्दः अपि अस्ति। तर्हि कथं? नानान्द्रः एवं खलु भविष्यति। नानान्द्रौ, नानान्द्राः एवं रीत्या रूपाणि। गविष्ठिर इति शब्दः वर्तते, निषादशब्दः वर्तते। बहवः परिचिताः शब्दाः अपि वर्तन्ते, नूतनाः अपि शब्दाः वर्तन्ते इति। समीचीनम्। एतावान् विशेषः एतत् सूत्रगतः वर्तते न गोपवनादिभ्यः इत्यत्र। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवत्येवम्। तिककितवादिभ्यो द्वन्द्वे इति। तत्र तिककितवादिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं रूपं भवति। द्वन्द्वे इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। तत्र तिकश्च कितश्च नाम विग्रहं पश्यन्तः स्मः। तिककितवादिभ्यः इत्यस्य विग्रहः द्रष्टव्यः। तिकश्च कितश्च तिककितवौ। तत्र आदिश्च आदिश्च आदि। एकः आदिशब्दः तिक इत्यनेन, द्वितीयः आदिशब्दः कित इत्यनेन सम्बध्यते। तौ आदि येषां ते तिककितवादयः। एवं खलु? तिकश्च कितश्च, कितश्च इति न कितवश्च इति क्षन्तव्यः। तिकश्च कितवश्च तिककितवौ। आदिश्च आदिश्च आदि। एकः आदिशब्दः तिक इत्यनेन सह सम्बध्यते, अपरः आदिः शब्दः कितव इति शब्देन सह सम्बध्यते। समीचीनम्। तौ आदि येषां ते तिककितवादयः इत्युच्यते। तेभ्यः तिककितवादिभ्यः एवं रीत्या विग्रहः अत्र उच्यते। विग्रहः एवं कर्तव्यः। द्वन्द्वगर्भः बहुव्रीहि समासः अत्र भवति। समीचीनम्। यस्कादिभ्यो गोत्रेत्यतः गोत्रेत्यनुवर्तते। तत्र लुकः अनुवर्तनं वर्तते। णक्षत्रियाश्रयितो योनिरुगणयोः तद्राजस्य बहुषु तेनैव स्त्रियाम् इत्यतः बहुषु तेनैव इति द्वयोः पदयोः अनुवर्तनं भवति। समीचीनम्। आम्, निषेधः अत्र न प्रवर्तते। निषेधस्य विषयः गोपवनादिगणाय एव आसीत्, अथवा निषेधस्य आरम्भः गोपवनादिगणाय एव आसीत्। ततः अग्रे निषेधः अत्र नानुवर्तते। समीचीनम्। इति कथं न इत्यस्य अनुवर्तनम् अत्र कुतः न इति चेत् व्याख्यानात्। व्याख्यानं ततः क्रियते। व्याख्यानं पुरस्कृत्य एवं वदामः। व्याख्यानं च लक्ष्यानुरोधेन भवतु। लक्ष्यं नाम उदाहरणम् इति। किं कथयति व्याख्याता? व्याख्याता साक्षात् उदाहरणे प्रविष्टः।
तर्हि सूत्रार्थः उक्तः वा इति चेत् उक्तः मूले शेषपूर्णेन। पश्यन्तु, एभ्यः नाम केभ्यः? तिककितवादिगणे पठिताः सन्ति ये शब्दाः तेभ्यः इत्यर्थः। समीचीनम्। अग्रे कथयति, गोत्रप्रत्ययस्य लुक् स्यात्। नाम एभ्यः शब्देभ्यः गोत्रप्रत्ययस्य नाम गोत्रार्थे विहितः यः प्रत्ययः तस्य प्रत्ययस्य लुक् भवति इति। समीचीनम्। इति तु सूत्रार्थः। परन्तु अस्माभिः तावत् अस्माकं परम्परानुसारेण एकवारं तिककितवादिगणः अपि द्रष्टव्यः वर्तते। तत्र तिककितवादिगणपठितानां शब्दानां पाठः कर्तव्यः वर्तते। एकवारं शब्दान् पठामि, अस्माभिः ते शब्दाः अनुवदनीयाः अथवा तत्र श्रवणं कर्तव्यं। शब्दाः एवं भवन्ति: तिककितवाः, ततः वङ्खरभण्डीरथाः अथवा वङ्खभण्डीरथाः एवमपि श्रूयते। उपकमलकाः, पफकनरकाः, बकनखगुदपरिणत्थाः, तदनन्तरम् उब्जककुभाः, ततः लङ्कशान्तमुखाः, ततः उत्तरशलङ्कटाः, ततः कृष्णाजिनकृष्णसुन्दराः, ततः भ्रष्टककपिष्ठलाः, ततः अग्निवेशदशेरुकाः। एते तिककितवादयः नाम एते शब्दाः तिककितवादयः नाम तिककितवादिगणे पठिताः वर्तन्ते इति क्वचित् गणपाठे पठन्नस्मि। अस्तु, भवतु। आम्, तर्हि व्याख्याता किं कथयति तत् पश्यन्तु। तैकायनश्च कैतवायनश्च इति मूले यदुक्तं तत् कथयति। मूले उक्तं खलु तैकायनश्च कैतवायनश्च कथयति। द्वन्द्वविग्रहप्रदर्शनं नाम उदाहरणं यत् साधनीयं वर्तते, तिककितवाः, तत्र द्वन्द्वे अयं विग्रहः प्रदर्शितः वर्तते मूले इत्यर्थः। समीचीनम्। आं, तर्हि कथयति विग्रहः कथं प्रदर्शितः? तैकायनश्च, तैकायनयश्च, क्षन्तव्यः, मया अशुद्धं पठितं। तैकायनयश्च कैतवायनयश्च, तैकायनः इति न, तैकायनयः इति बहुवचने अस्ति। कः अत्र मूलशब्दः? तैकायनी इति शब्दः। तैकायनी इति इकारान्तशब्दः, तस्य रूपसिद्धिः करिष्यते। समीचीनं। तैकायनयश्च कैतवायनयश्च इति। तैकायनी इत्यस्य बहुवचने तैकायनयः। कैतवायनी इति शब्दस्य यथा हरिशब्दस्य हरयः तद्वत् एवं कैतवायनी इत्यस्य शब्दस्य बहुवचने कैतवायनयः इति रूपं भवति। समीचीनं। कथयति तिकादिभ्यः फिङ् इति तस्य लुक् तिककितवाः इति। तर्हि रूपसिद्धिः अत्र कर्तव्या जागरूकतया। समीचीनं। तत्र तदेव तिकस्य गोत्रापत्यानि इति विग्रहः कर्तव्यः तैकायनयः इत्यस्य साधनाय। कितवस्य गोत्रापत्यानि एवं रीत्या तत्र तिकशब्दात् अपि च कितव इत्यस्मात् शब्दात् फिञ् इति प्रत्ययः भवति। समीचीनं। का स्थितिः जायते? अयं फिञ् कस्मिन् अर्थे भवति? तदेव गोत्रापत्यार्थे भवति।
समीचीनं। फिञ् प्रत्ययः केन तिकादिभ्यः फिञ् इति यत्र मूले अत्र उक्तं वर्तते। तच्च सूत्रम् अग्रे पठिष्यते। समीचीनं। का स्थितिः जायते उभयत्रापि? तिक आयनि कितव आयनि। कुतः? तिक् फिञ्, फिञः फि अवशिष्यते। फि इत्यत्र यः फ इति यद् फ इति व्यञ्जनं तस्य स्थाने आयनेयीनीयः इत्यनेन आयनादेशः। अतः तिक आयन इ आदिवृद्धिः तैकायनि कैतवायनि इति सिद्ध्यति। एवं खलु? अतः तत्र तैकायनिः तैकायनी तैकायनयः एवं रीत्या बहुवचने रूपं लभ्यते। इदं किं? तैकायनयः, तैकायनी इति शब्दः खलु, तैकायन। एवमेव कैतवायनिः कैतवायनी कैतवायनयः एवं रीत्या रूपाणि लभ्यन्ते। तेषाम् अत्र बहुवचनम् उक्तं वर्तते। तैकायनयश्च कैतवायनयश्च तिकादिभ्यः फिञ्। समीचीनम्। तर्हि तत्र तैकायनयश्च कैतवायनश्च इति लौकिकविग्रहः यः वर्तते तत्र किमुच्यते पश्यन्तु। एभ्यः गोत्रप्रत्यये लुक् नाम एभ्यः गोत्रप्रत्ययस्य बहुत्वे लुक् स्यात् परन्तु द्वन्द्वे एव इति तत्र विशेषः। अतः एव द्वन्द्वे इति साक्षात् उक्तं खलु, सूत्रे एव उक्तं वर्तते खलु। अतः द्वन्द्वसमासे एषा व्यवस्था। पृथक् पृथक्तया यदा भवतः तदा तु न, तदा तु तैकायनयः इत्यत्र फिञः श्रवणं भवत्येव बहुवचने अपि। अतः एव तैकायनिः तैकायनी तैकायनयः इत्येवं रूपाणि अस्माभिः अधुनैव दृष्टानि श्रुतानि च। एवमेव कैतवायनिः कैतवायनी कैतवायनयः एवं रीत्या रूपाणि भवन्ति। तिकः कश्चन कैतवश्च कश्चन, तस्य अपत्यविषये गोत्रापत्यविषये इदम् उच्यमानं वर्तते। समीचीनं। परन्तु यदा अनयोः द्वयोः अपि द्वन्द्वः कर्तव्यः, कयोः? तिक्कितवादिगणे पठिताः ये सन्ति शब्दाः, तत्रापि पूर्वपदत्वेन तिकादयः यदा भवन्ति, उत्तरपदत्वेन कितवादयः यदा भवन्ति, ते पूर्वपदत्वेन ये तिकादयः अपेक्षिताः सन्ति तेऽपि अस्मिन्नेव गणे वर्तन्ते। उत्तरपदत्वेन ये कितवादयः अपेक्षिताः सन्ति अत्र द्वन्द्वे ते अपि अस्मिन्नेव गणे वर्तन्ते। पूर्वपदत्वेन ये तिकादयः अपेक्षिताः सन्ति तेषां तिक इति आदिः वर्तते। उत्तरपदत्वेन कितवादयः ये अपेक्षिताः वर्तन्ते तेषां कितवः आदिः वर्तते इति बुद्धौ स्थापनीयम्। समीचीनं। तर्हि यदा उभयोः अपि द्वन्द्वः कर्तव्यः, तैकायनश्च कैतवायनश्च, तदा तिककितवादिभ्यो द्वन्द्वे इत्यनेन तत्र गोत्रप्रत्ययस्य बहुत्वे लुक् वक्तव्यः। गोत्रप्रत्ययः कः? फिञ्। तैकायनि इत्यत्रापि कैतवायनि इत्यत्रापि, एवं खलु। अतः अलौकिकसमासः प्रातिपदिकसंज्ञा सुब्लुक् अलौकिकविग्रहादिकं विधाय तर्हि किम् अवशिष्यते? तैकायनि कैतवायनि इति अवशिष्यते। ततः तिक्कितवादिभ्यो द्वन्द्वे इत्यनेन फिञः लुक्, फिञ गच्छति। फिञ नास्ति यदि तर्हि आदिवृद्धिरपि न तिष्ठति, मूलशब्दः तथैव तिष्ठति, आयन्नादेशोऽपि न भवति। यतः निमित्तापाये नैमित्तिकानां सर्वेषामपि अपायः अत्र भवति, अतः मूलशब्दः तथैव तिष्ठति। अतः तिक कितव इत्येव अवशिष्यते। तस्य च बहुवचने द्वन्द्वे तिककितवाः इति रूपं भवति। समीचीनं। तर्हि तत्र अपि च अत्र द्वन्द्वः वर्तते, अतः एकवचनं न भवति। इतरेतर योगद्वन्द्वः एकवचनं न भवति, द्विवचनमपि न भवति, बहुवचनं भवति। केवले बहुवचने तु तस्य प्रत्ययस्य लुक् भवति, अतः तिक्कितवाः इत्येव भवति। एवं खलु। समाहारनपुंसकं यदि विवक्षणीयं तर्हि तु नित्यतया एकवचनमेव भविष्यति। तर्हि तु तैकायनकैतवायनम् इति वक्तव्यम्, वा न वा? परन्तु समाहारः
अत्र भवति मानवा इत्यत्रापि चिन्तनं कर्तव्यं। कश्चन निषेधः प्रतिषेधः अस्ति वा न वा इत्यादि अपि चिन्तनीयं भवतु नाम। एवञ्च तत्र अन्यानि अपि उदाहरणानि वर्तन्ते। भवन्तः वृत्तिग्रन्थं तत्र द्रक्ष्यन्ति यदि सः अपरमपि उदाहरणमुदाहरति, अपरं शब्दं स्वीकृत्य वाङ्खरयश्च भण्डीरथयश्च, वङ्खरभण्डीरथाः इति। तत्रापि अतञ् इत्यनेन इञ इति प्राप्तः भवति, नाम एकवचने वाङ्खरिः इति रूपं भवति, द्विवचने वाङ्खरी, बहुवचने वाङ्खरयः। भाण्डीरिः, द्विवचने भाण्डीरी, बहुवचने भाण्डीरयः। नैव भाण्डीरथिः, सत्यं, भण्डीरथ इति शब्दात् खलु तत्र इञ इति अपत्यार्थकः। अतः वाङ्खरयश्च भाण्डीरथयश्च वङ्खरभण्डीरथाः, एवं तत्र अन्यदपि उदाहरणं दत्तम्। एवञ्च अस्मिन् गणे अन्येपि ये शब्दाः वर्तन्ते तान् सर्वानपि शब्दान् दृष्ट्वा वयं तत्र सङ्गतिं कर्तुं शक्नुमः। समीचीनम्। अस्तु, तर्हि अन्यान् शब्दान् स्वीकृत्य यथा उपकलमकाः, नाम सिद्धाः एव सन्ति अत्र शब्दाः पठिताः, नाम लुक्सहिताः पठिताः वर्तन्ते। तर्हि इमानि उदाहरणानि एवं रीत्या अत्र ज्ञातव्यानि इति विशेषः। व्याख्याता किं कथयति पश्यामः। द्वन्द्वविग्रहप्रदर्शनम् अस्तु दृष्टम्। अग्रे कथयति तिककितवाः इति। अग्रे कथयति द्वन्द्वे इति सप्तमी निर्देशात् पदद्वयादपि फिञो लुकु इति। द्वन्द्वः कदा सम्पद्यते, यदा पदद्वयं भवति। अतः अत्र अयं संशयः न कर्तव्यः, कः यत् कस्यचन एकस्य एव पदस्य फिञः लुक् भविष्यति, पूर्वपदस्य वा उत्तरपदस्य वा न। द्वन्द्वे इति निर्दिष्टम्, एवं रीत्या निर्देशस्तत्र कृतः वर्तते। अतः एवं निर्देशबलात् तत्र पदद्वयस्यापि यः फिञ वर्तते, अथवा पदद्वयादपि विहितः यः फिञ वर्तते तस्य लुक् भवति इत्यर्थः। समीचीनम् इति अयं कश्चन एतावान् विशेषः अस्मिन् सूत्रे वर्तते। तत्र अन्ये विशिष्टाः शब्दाः तु अस्माभिः अत्र दृष्टाः एव। अवशिष्टे निमेषद्वये अन्यमपि द्वित्रान् शब्दान् इतोपि द्रक्ष्यामः। पफकनरकाः इत्यस्ति, अथवा तृतीयं शब्दं पश्यन्तु, उपकलमकाः इति। तर्हि अत्रापि अकारान्तत्वात् तत्र नाम इञ प्रत्ययः प्राप्तः स्यात्, तस्य तत्कृते बहुत्वे तिकादिभ्यो द्वन्द्वे इत्यनेन, अपि च द्वन्द्वसमासः अपि अपेक्षितः। द्वन्द्वे तत्र उपकलमकाः इति उदाहरणं ज्ञातव्यम् अस्माभिः। समीचीनम्। लङ्कशान्तमुखाः, उत्तरशलङ्कटाः, कृष्णाजिनकृष्णसुन्दराः, भ्रष्टककपिष्ठलाः, अपि च अर्थविषये तु ज्ञातव्यं, तदर्थम् ऐतिह्यं द्रष्टव्यम् इति तु पूर्वमपि भवतां सविधे मुहुः उक्तमेव वर्तते। भवतु अग्रिमं सूत्रम् अद्य आरम्भणीयमासीत् इति चिन्तितं, परन्तु तत्र समयः कालः अपेक्षितः इति कृत्वा अग्रिमे पाठे एव तस्य सूत्रस्य आरम्भः भविष्यति। अद्यतनपाठस्तु तावत् इहैव अस्माभिः उपसंह्रियते। इदानीम् अग्रे उपकादिभ्योऽन्यतरस्याम् इति सूत्रम् आदाय वयं पठिष्यामः। एवं तर्हि
अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्यास्य 29 पाठः एषः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः। क्षन्तव्यः 29 न 29 पाठः, 30 पाठः अग्रिमः आरप्स्यते।